वैदिकाः सर्वेषां कृते वैदिकाः सर्वेषां कृते एतत् अकौंट नंबर पृच्छतु नेट ट्रांसफर करोतु डिजिटल लोकेश महामहोदय वयम् इदानीम् अस्तु अहं वित्तकोषे गत्वा धनं आनयति परन्तु मोदीजी मैलापुर आगच्छतु अहं पश्यामि हरिओम जय श्री कृष्ण मैं हूँ रामलाल मेरा दुकान है पेरिस में है मैं हूँ रामलाल मेरा दुकान पेरिस में मिन स्ट्रीट में मैं होलसेल व्यापारी मम नाम रामलाल अस्ति अहम एक होलसेल व्यापारी अस्मि मम व्यवहार कदापि धनरूपेण एव भवति अहम धनमेव स्वीकरोमि मम क्रेडिट कार्ड अपि नास्ति डेबिट कार्ड अपि न स्वीकरोमि अहम बिल अपि न ददामि मम विजिटिंग कार्ड अपि नास्ति इदानीं मम हस्ते 20 लक्ष रूप्यकम् अस्ति अहम किं करोमि ये बाप रे ये मोदी जी ने क्या कमाल किया है ये डीमोनेटाइजेशन करके मेरा सिर के ऊपर थप्पड़ डाल दिया है पाषाणम न आशाभिः एव पतितमस्ति भवतस्य एवं मजी किं करणीयमिति भवानेव वदतु जी उपायः एते वदति किल डीमोनिटैजेशन् जरा वदतु जी एतत् किम् इति कृपया वदतु डीमोनिटैजेशन् आम् नंबर टू अकाउंट किल आम् जी कति लक्षकानि विंशति विंशति रस्तानि सर्वाणि अदेव डीमोनिटैजेशन् भवति अनिष्ट मार्गेन प्राप्तं धनं आम जी कष्टमेव इदानीं ददाति आम जी हम भवतः कष्टं तत् लोकहिताय देशहिताय इष्टं भवति इति नष्टमेव न किदाय अस्तु धन्यवाद अहम् आटो चालकः मम कृते लक्षं वा कोटि वा किमपि नास्ति मम कृते ब्लाक् मनि अपि भवितुं न अर्हति अहं किमर्थं एतद् कष्टम् अनुभवामि आम् तदपि कष्टं किल कष्टम् अनुभवति वा आम् भगिनि अस्तु अहम् एकं प्रश्नं पृच्छामि अस्तु अस्माकं देशस्य सीमा अस्ति किल बार्डर् मध्ये पाकिस्तान बॉर्डर अस्ति तत्र बहवः सैनिकाः युद्धं कुर्वन्ति किल किमर्थं युद्धं कुर्वन्ति देशरक्षणार्थं देशरक्षणार्थमेव युद्धं कुर्वन्ति तत्र सन्देहः अस्ति वा नास्ति किल देशः इत्युक्ते कः वयमेव किल अस्माकं रक्षणार्थमेव ते अहोरात्रं सीमाप्रदेशे स्थित्वा युद्धं कुर्वन्ति अस्माकं रक्षणार्थमेव भारतीयानाम् अस्माकं रक्षणार्थम् एवमेव अस्माकं भविष्यत्कालरक्षणार्थम् एव अस्माकं प्रधानमन्त्रिणा मोदीवर्येण डिमोनिटैजेशन् इति विषयः प्रस्तावितः अस्ति अस्तु भवती एतत् अस्माकं रक्षणार्थम् इति चिन्तयित्वा किञ्चित् कालं तात्कालिकं कष्टं वयं सोढुं शक्नुमः एतत् सर्वम् अस्माकं भविष्यत् रक्षणार्थम् इति सर्वे अपि मनसि सम्यक् स्थापयन्तु मया किमर्थं कष्टम् अनुभवितव्यं मया किमर्थं कष्टं मया किमर्थम् इति पुनः पुनः प्रश्नं न पृच्छन्तु एतत् कष्टं सर्वं तात्कालिकं केवलम् एकमासात्मकं कष्टमेव अनन्तरं सर्वं सम्यक् भविष्यति एतत् अस्माकं रक्षणार्थम् इति वयम् अवगच्छामः अस्तु भगिनि भवतः भाषणे सत्यमस्ति अहम् अङ्गीकरोमि निश्चयं मम चिन्तनं परिवर्तनं करोमि धन्यवादः